ऋष्यशृङ्गस्याङ्गदेशानयनप्रकारः सुमन्त्रश्चोदितो राज्ञा प्रोवाचेदं वचस्तदा यदर्स्य शृङ्गस्त्वानीतः शृणु मे मन्त्रिभिः सह रोमपादमुवाचेदं सहामात्यः पुरोहितः उपायो निरपायोऽयमस्माभिरभिमन्त्रितः ऋष्यशृङ्गो वनचरस्तपः स्वाध्यायने रतः अनभिज्ञः स नारीणां विषयाणां सुखस्य च इन्द्रियार्थैरभिमतैर्नरचित्तप्रमातिभिः पुरमानाययिष्यामः क्षिप्रं चाद्यवसीयताम् गणिकास्तत्र गच्छन्तु रूपवत्यः स्वलङ्कृताः प्रलोभ्य विविधोपायैरानेष्यन्तीह सत्कृताः श्रुत्वा तदेति राजा च प्रत्युवाच पुरोहितं पुरोहितो मन्त्रिणश्च तदा चक्रुश्च ते तदा वारमुख्यास्तु तच्छ्रुत्वा वनं प्रविविसुर्महत् आश्रमस्याविदूरेऽस्मिन् यत्नं कुर्वन्ति दर्शने ऋषिपुत्रस्य धीरस्य नित्यमाश्रमवासिनः पितुः स नित्यसन्तुष्टो नातिचक्राम चाश्रमात् न तेन जन्म प्रभृति दृष्टपूर्वं तपस्विना स्त्री वा पुमान् वा यच्चान्यत्सत्त्वं नगरराष्ट्रजम् ततः कदाचित्तं देशमाजगाम यदृच्छया विभण्डकसुतस्तत्र ताश्चापश्यद्वराङ्गनाः ताश्चित्रवेषाः प्रमदा गायन्त्यो मधुरस्वरैः ऋषिपुत्रमुपागम्य सर्वा वचनमब्रुवन् कस्त्वं किं वर्तसे ब्रह्म ज्ञातुमिच्छामहे वयम् एकस्त्वं विजने घोरे वने चरसि संसनः अदृष्टरूपास्तास्तेन काम्यरूपा वने स्त्रियः हार्दात्तस्य मतिर्जाता ह्यख्यातुं पितरं स्वकम् पिता विभण्डकोऽस्माकं तस्याहं सुता औरसः ऋष्यशृङ्ग इति ख्यातं नाम कर्म च मे भुवि इहाश्रमपदेऽस्माकं समीपे सुभदर्शनाः करिष्ये वोऽत्र पूजां वै सर्वेषां विधिपूर्वकम् ऋषिपुत्रवचः श्रुत्वा सर्वासां मतिरास वै तदाश्रमपदं द्रष्टुं जग्मुः सर्वाश्च तेन ताः आगतानां ततः पूजां ऋषिपुत्रश्चकारः इदमर्घ्यमिदं पाद्यमिदं मूलमिदं फलं प्रतिगृह्य तु तां पूजां सर्वा एव समुत्सुकाः ऋषेर्भीतास्तु शीघ्रं ता गमनाय मतिं ददुः अस्माकमपि मुख्यानि फलानीमानि वै द्विज गृहाण प्रति भद्रं ते भक्षयस्व चमाचिरम् ततस्तास्तं समालिङ्ग्य सर्वा हर्षसमन्विताः मोदकान् प्रददुस्तस्मै भक्ष्यांश्च विविधान् शुभान् तानि चास्वाद्य तेजस्वी फलानीति स्म मन्यते अनास्वादितपूर्वाणि वने नित्यनिवासिनाम् आपृच्छ्य च तदा विप्रं व्रतचर्यां निवेद्य च गच्छन्ति स्मापदेशात्ताः भीतास्तस्य पितुः स्त्रियः गतासु तासु सर्वासु काश्यपस्यात्मजो द्विजः अस्वस्थहृदयश्चासीद्दुःखात् सम्परिवर्तते ततोपरेद्युस्तं देशमाजगाम स वीर्यवान् मनोज्ञा यत्र ता दृष्टा वारमुख्याः स्वलङ्कृताः दृष्ट्वैव च तदा विप्रमायान्तं हृष्टमानसाः उपसृत्य ततः सर्वास्तास्तमूचुरिदं वचः एह्याश्रमपदं सौम्य ह्यस्माकमिति चाब्रुवन् तत्राप्येष विधिः श्रीमान् विशेषेण भविष्यति श्रुत्वा तु वचनं तासां मुनिस्तद्हृदयङ्गमम् गमनाय मतिं चक्रे तं च निन्युस्तदा स्त्रियः तत्र चानीयमाने तु विप्रे तस्मिन् महात्मनि ववर्ष सहसा देवो जगत्प्रह्लादयंस्तदा वर्षेणैवागतं विप्रं विषयानिकि स्वं नराधिपः प्रत्युद्गम्य मुनिं प्रीतः शिरसा च महीं गतः अर्घ्यं च प्रददौ तस्मै नियतः सुसमाहितः वव्रे प्रसादं विप्रेन्द्रान्मा विप्रं मन्युराविशेत् अन्तःपुरं प्रविश्यास्मै कन्यां दत्त्वा यथाविधि शान्तां शान्तेन मनसा राजा हर्षमवापसः एवं स न्यवसत्तत्र सर्वकामैः सुपूजितः ऋष्यशृङ्गो महातेजाः शान्तया सह भार्यया इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे 10 सर्गः।